किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः
कोठीरे स्खलसिजहिजम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कठोरे कोठीरे स्खलसिजहिजम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कठोरे कोठीरे स्खलसिजहिजम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कठोरे कोठीरे स्खलसिजहिजम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कठोरे कोठीरे स्खलसिजहिजम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कठोरे कोठीरे स्खलसिजहिजम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कठोरे कोठीरे स्खलसिजहिजम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कठोरे कोठीरे स्खलसिजहिजम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कठोरे कोठीरे स्खलसिजहिजम्भारिमकुटम्
प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम्
भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते
किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः
कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम्
प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम्
भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम्
भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते
किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते
किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः
कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसिजहि जम्भारि मकुटम्
प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारि मकुटम्
प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरःकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारिमकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरःकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारिमकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरःकैटभभिदः कटोरे कोठीरे स्खलसि जहि जम्भारिमकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते। మా వీడియో మీకు నచ్చినట్లయితే కిందనున్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి పక్కనే ఉన్న గంట సింబల్ నొక్కండి.